श्रीगुरुभ्यो नमः। हरिः ओम्। श्री गोपाल सहस्रनाम स्तोत्रम्। श्री पार्वती उवाच कैलासशिखरे रम्ये गौरी पृच्छति शङ्करम् ब्रह्माण्डाखिल नाथस्त्वं सृष्टिसंहारकारकः त्वमेव पूज्यसे लोकैर्ब्रह्म विष्णुसुरादिभिः नित्यं पठसि देवेश कस्य स्तोत्रं महेश्वर आश्चर्यम् इदमाख्यानं जायते मयि शङ्कर तत्प्राणेश महाप्राज्ञ संशयं छिन्दि मे प्रभो। श्रीमहादेव उवाच धन्यासी कृतपुण्यासी पार्वती प्राणवल्लभे रहस्याति रहस्यं च यत्पृच्छसि वरानने स्त्रीस्वभावान् महादेवी पुनस्त्वं परिपृच्छसि गोपनीयं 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 प्रयत्नतः धत्ते च सिद्धिहानि स्यात् तस्मात् यत्नेन गोपयेत् इदं रहस्यं परमं पुरुषार्थप्रदायकम् धनरत्नौघमाणिक्यं तुरङ्गं च गजादिकम् ददाति स्मरणादेव महामोक्षप्रदायकम् तत्तेऽहं सम्प्रवक्ष्यामि शृणुष्वावहिता प्रिये। योऽसौ निरञ्जनो देवश्चित्स्वरूपी जनार्दनः संसारसागरोत्तारकारणाय नृणां सदा श्रीरङ्गादिकरूपेण त्रैलोक्यं व्याप्य तिष्ठति ततो लोका महामूढा विष्णुभक्तिविवर्जिताः निश्चयं नाधिगच्छन्ति पुनर्नारायणो हरिः निरञ्जनो निराकारो भक्तानां प्रीतिकामदः वृन्दावनविहाराय गोपालं रूपमुद्वहन् मुरलीवदनादारी राधायै प्रीतिमावहन् अंशांशेभ्यः समुन्मील्य पूर्णरूपकलायुधः श्रीकृष्णचन्द्रो भगवान् नन्दगोपवरोद्यतः धरणीरूपिणी मातृ यशोधानन्ददायकः द्वाभ्यां प्रयाचितो नातो देवक्यां वसुदेवतः ब्रह्मणाभ्यर्थितो देवो देवैरपि सुरेश्वरी जातो वन्यां मुकुन्दोऽपि मुरलो वेदरेचिका तया सार्धं वचकृत्वा ततो जातो महीतले संसारसार सर्वस्वं श्यामलं महदुज्ज्वलम् एतज्ज्योतिरहं वेद्यं चिन्तयामि सनातनम् घौरतेजो विनायस्तु श्यामतेजस्समर्चयेत् जपेद्वाद्यायते वापि स भवेत्पातकी शिवे स ब्रह्मः सुरापि च स्वर्णस्थेयी च पञ्चमः एतैर्दोषैर्विलिप्येत तेजो भेदान् महेश्वरी तस्माज्ज्योतिरभूद्वेद राधा माधव रूपकम्
तस्मात् इदं महादेवी गोपालेनैव भाषितम् धुर्वाससो मुनेर्मोहे कार्तिक्यां रासमण्डले ततः पृष्टवती राधा सन्देहभेदमात्मनः निरञ्जनात् समुत्पन्नं मयाधीतं जगन्मयी श्रीकृष्णेन ततः प्रोक्तं राधायै नारदाय च ततो नारदतः सर्वे विरला वैष्णवा जनाः खलौ जानन्ति देवेशी गोपनीयं प्रयत्नतः शटाय कृपणाय तद्धाम्बिकाय सुरेश्वरी ब्रह्महत्याम् अवाप्नोति तस्माद् यत्नेन गोपयेत् पाठकरणे कीविति अस्य श्रीगोपालसहस्रनामस्तोत्रमहामन्त्रस्य श्रीनारद ऋषिः अनुष्टुप् छन्दः श्रीगोपालो देवता कामो बीजम् मायाशक्तिः चन्द्रकीलकम् श्रीकृष्णचन्द्रभक्तिरूपफलप्राप्तये श्रीगोपालसहस्रनामस्तोत्रजपे विनियोगः अथ ध्यानम् कस्तूरीतिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे वरमौक्तिकं करतले वेणुं करे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कण्ठे च मुक्तावलिम् गोपस्त्री परिवेष्टितो विजयते गोपालचूडामणिः फुल्लेन्दीवरकान्तिमिन्दुवदनं बर्हावतं सप्रियम् श्रीवत्साङ्कमुदारकौस्तुभधरं पीताम्बरं सुन्दरम् गोपीनां नयनोत्फलार्चिततनुं गोगोपसङ्गावृतम् गोविन्दं कलवेणुवादनपरं दिव्याङ्गभूषं भजे अतः सहस्रनामस्तोत्रम् ॐ क्लीं देवः कामदेवः कामबीजशिरोमणिः श्रीगोपालो महीपालो सर्ववेदान्तपारगः कृष्णः कमलपत्राक्षः पुण्डरीकसनातनः गोपतिर्भूपतिर्शास्ता प्रहर्ता विश्वतोमुखः आदिकर्ता महाकर्ता महाकालप्रतापवान् जगज्जीवो जगद्दाता जगद्भर्ता जगद्वसुः मत्स्यो भीमकुः भर्ता हर्ता वाराहमूर्तिमान् नारायणो हृषीकेशो गोविन्दो गरुडध्वजः गोकुलेन्द्रो महीचन्द्रः शर्वरी प्रियकारकः कमलामुकलोलाक्ष पुण्डरीकशुभावहः धुर्वासा कपिलो भौमः सिन्धुसागरसङ्गमः गोविन्दो गोपतिर्गोपः कालिन्दी प्रेमपूरकः गोपस्वामी गोकुलेन्द्रो गोवर्धनवरप्रदः नन्दादिगोकुलत्राता धाता दारिद्र्यभञ्जनः
सर्वमङ्गलदाता च सर्वकामप्रदायकः आदिकर्ता महीभर्ता सर्वसागरसिन्धुजः गजगामी गजोद्धारी खामी खामकलानिधिः खलङ्करहितश्चन्द्रो बिम्बस्य बिम्बसत्तमः मालाकारकृपाकारकोकिलस्वरभूषणः रामो नीलाम्बरो देवो हलीधुर्दममर्दनः सहस्राक्षपुरीभेत्ता महामारी विनाशनः शिव शिवतमोपेता फलाराति प्रपूजकः कुमारी वरदायी चत्वरेण्यो मीनकेतनः नरो नारायणो धीरो राधापतिरुधारधीः श्रीपति श्रीनिधि श्रीमान् मापति प्रतिराजः वृन्दापति कुलग्रामी धामी ब्रह्म सनातनः रेवती रमणो रामप्रियश्चञ्चललोचनः रामायण शरीरोऽयं रामो रामश्रियपतिः शर्वर शर्वरी शर्वः सर्वत्र शुभदायकः राधा राधयिता राधी राधा चित्तप्रमोदकः राधा रतिसुखोपेत राधा मोहन तत्परः राधा वशीकरो राधा हृदयाम्बोजषट्पदः राधा लिङ्गन सम्मोह राधा नर्तन कौतुकः राधा सञ्जात सम्प्रीतो राधा काम्यफलप्रदः वृन्दापति कोशनिधि खोकशोक विनाशनः चन्द्रापति चन्द्रपति चण्डकोदण्डभञ्जनः रामो दाशरथी राम भृगुवंशसमुद्भवः आत्मा रामो जितक्रोधो मोहो मोहान्धभञ्जनः वृषभानुभवो बाबकाश्यपी करुणानिधिः कोलाहलो हलीहाली हेली हलधरप्रियः राधा मुखाब्जमार्ताण्ड भास्करो रविजाविदुः विधिर्विदाता वरुणो वारुणो वारुणी प्रियः रोहिणी हृदयानन्दो वसुदेवात्मजो बली नीलाम्बरो रौहिणेयो जरासन्दपदोमलः नागो नवम्बो विरुधो वीरः वरदो बली घोपतो विजयी विद्वान् शिपिविष्टसनातनः परशुराम वचोग्राही वरग्राही शृगालः दमघोषोपधेष्टा च रथग्राही सुदर्शनः वीरपत्नी यशस्त्राता जराव्याधि विघातकः द्वारकावास तत्त्वज्ञ हुताशनवरप्रदः यमुना वेगसंहारी नीलाम्बरधर प्रभुः विभुशरासनो दन्वी गणेशो गणनायकः लक्ष्मणो लक्षणो लक्ष्यो रक्षो वंशविनाशनः वामनो वामनीभूतो वामनो वामनारुहः यशोदानन्दनकर्ता यमलार्जुनमुक्तिदः उलूखली महामानी धामबद्धः वयीषमी
भक्तानुखारी भगवान् केशवो बलदारकः खेशिहा मधुहा मोही वृषासुरविघातकः अगासुरविनाशी च भूतना मोक्षदायकः खुब्जा विनोदी भगवान् कंसमृत्युर्महामकी अश्वमेधो वाजपेयो गोमेधो नरमेधवान् खन्दर्पकोटिलावण्यश्चन्द्रकोटिसुशीतलः रविकोटिप्रतीकाशो वायुकोटिमहाबलः ब्रह्मा ब्रह्माण्डकर्ता च कमलावाञ्छितप्रदः कमला कमलाक्षश्च कमलामुकलोलुपः कमलव्रतधारी च कमलापपुरन्दरः सौभाग्यादिकचित्तोऽयं महामायी मधोत्कटः तारकारिसुरत्राता मारीचक्षोपखारकः विश्वामित्रप्रियोदान्तो रामो राजीवलोचनः लङ्कादिपक्कुलध्वंसी विभीषणवरप्रदः सीतानन्दकरो रामो वीरो वारिधिबन्धनः खरदूषणसंहारी साकेतपुरवासवान् चन्द्रावलीपतिक्कूलखेशी कंसवधोमलः माधवो मधुहा माध्वी माध्वीको माधवो विदुः मुञ्जाटवीगाहमानद्धेनुखारिर्दरात्मजः वंशीवटविहारी च गोवर्धनवनाश्रयः ततातालवनोद्देशी भाण्डीरवनशङ्कः तृणावर्तकृपाकारी वृषभानुसुधापतिः राधा प्राणसमो राधा वदनाब्जमधुव्रतः गोपीरञ्जनदैवज्ञ लीलाकमलपूजितः क्रीडाकमलसन्दोह गोपिका प्रीतिरञ्जनः रञ्जको रञ्जनो रङ्गो रङ्गीरङ्गमहीरुहः कामकामारिभक्तोऽयं पुराणपुरुषः कविः नारदो देवलो भीमो भालो भालमुखाम्बुजः अम्बुजो ब्रह्मसाक्षी च योगी दत्तवरो मुनिः ऋषभपर्वतो ग्रामो नदीपवनवल्लभः पद्मनाभः सुरज्येष्टि ब्रह्मा रुद्रो हि भूषितः गणानां त्राणकर्ता च गणेशो ग्रहिलोग्रही गणाश्रयो गणाध्यक्ष क्रोडीकृतजगत्त्रयः यादवेन्द्रो द्वारकेन्द्रो मथुरा वल्लभो दुरी भ्रमरः कुन्तली कुन्ती सुतरक्षो महामकी यमुना वरधाता च काश्यपस्य वरप्रदः शङ्खचूडवधोद्दामो गोपीरक्षणतत्परः पाञ्चजन्यकरो रामी त्रिरामी वनजो जयः फाल्गुणः फाल्गुणसखो विराधवदखारकः रुक्मिणी प्राणनाथश्च सत्यभामा प्रियङ्करः कल्पवृक्षो महावृक्षधानवृक्षो महाबलः अंकुशो भूसुरो बाबो भ्रामको वामको हरिः
सरलः शाश्वतो वीरो यदुवंशी शिवात्मकः प्रद्युम्नो बलकर्ता च प्रहर्ता दैत्यः प्रभुः महादनी महावीरो वनमाला विभूषणः तुलसीदाम शोभाढ्यो जालन्धर विनाशनः शोरः सूर्यो मृदण्डश्च भास्करो विश्वपूजितः रविस्तमोह वह्निश्च बाडवो बडवानलः दैत्यदर्प विनाशी च गरुडो गरुडाग्रजः गोपीनाथो महानाथो वृन्दानाथो विरोधकः प्रपञ्ची पञ्चरूपश्च लता गुल्मश्च गोपतिः गङ्गा च यमुना रूपो गोदा वेत्रवती तथा कावेरी नर्मदा ताप्ती गण्डकी सरयुस्तथा राजसस्तामसः सत्त्वी सर्वाङ्गी सर्वलोचनः सुधामयोऽमृतमयो योगिनी वल्लभः शिवः बुद्धो बुद्धिमतां श्रेष्ठो विष्णुर्जिष्णुशचीपतिः वंशी वंशधरो लोकविलोको मोहनाशनः रवरावो रवो रावो भलो भालबलाहकः शिवो रुद्रो नलो नीलो लाङ्गलीलाङ्गलाश्रयः भारतपावनो हंसो हंसारूढो जगत्पतिः मोहिनी मोहनो मायी महामायो महामगी वृषो वृषाकपिक्कालखाली दमनकारकः खुब्जा भाग्यप्रदो वीर रजकक्षयकारकः कोमलो वारुणो राजा जलजो जलधारकः हारकः सर्वपापघ्नः परमेष्टि पितामहः खड्गधारी कृपाकारी राधारमणसुन्दरः द्वादशारण्यसम्भोगी शेषनागफणालयः खामश्यामः सुखश्रीधः श्रीपतिः श्रीनिधिकृती हरिर्नारायणो नारो नरोत्तम इषु प्रियः गोपाली चित्तहर्ता च कर्ता संसारतारकः आदिदेवो महादेवो गौरी गुरुरनाश्रयः साधुर्मधुर्विधुर्दाता त्राता क्रूरपरायणः रोलम्बी च हयग्रीवो वानरारिर्वनाश्रयः वनं वनीवनाध्यक्षः महावन्द्यो महामुनिः श्यामन्तकमणिप्राज्ञो विज्ञो विघ्नविघातकः गोवर्धनो वर्धनीयः वर्धनो वर्धनप्रियः वर्धन्यो वर्धनो वर्धी वार्धिष्णुसुमुखप्रियः वर्धितो वृद्धको वृद्धो वृन्दारकजनप्रियः गोपालरमणी भर्ता साम्बकुष्ठविनाशकः रुक्मिणी हरण प्रेम प्रेमी चन्द्रावलीपतिः श्रीकर्ता विश्वभर्ता च नरो नारायणो बली घनो गणपतिश्चैव दत्तात्रेयो महामुनिः व्यासो नारायणो दिव्यो भव्यो भावुकदारकः
श्वश्रेयसं शिवं भद्रं भावुकं भाविकं शुभम् शुभात्मकशुभशस्ता प्रशस्ता मेघनादः ब्रह्मण्यदेवो दीनानाम् उद्धारकरणक्षमः कृष्णकमलपत्राक्ष कृष्णकमललोचनः कृष्णकामी सदा कृष्णः समस्तप्रियकारकः नन्दो नन्दी महानन्दी मादी मादनकक्किली मिली हिली गिली गोली घोलो गोलालयो गुली घुग्गुली मारकी शाकी वटपिप्पलककृती म्लेच्छः कालहर्ता च यशोदा यश एव च अच्युतः केशवो विष्णुहरिसत्यो जनार्दनः हंसो नारायणो लीलो नीलो भक्तिपरायणः जानकी वल्लभो रामः विरामो विघ्ननाशनः सह भानुर्महाभानुर्वीरबाहुर्महोदधिः समुद्रब्धिरघूपारपारावारसरित्पतिः गोकुलानन्दकारी च प्रतिज्ञापरिपालकः सदा रामकृपा रामः महारामो धनुर्धरः पर्वतः पर्वताकारो गयो घेयो द्विजप्रियः खम्बलाश्वतरो रामो रामायणप्रवर्तकः ह्यौर्दिवो दिवसो दिव्यो भव्यो भाविभयापहः पार्वती भाग्यसहितो भर्ता लक्ष्मी विलासवान् विलासी साहसी सर्वी गर्वी गर्वितलोचनः मुरारिर्लोकधर्मज्ञज्जीवनो जीवनान्तकः यमो यमादियमनो यामी यामविदायकः पांशुलीपांसु पाण्डुर्अर्जुनवल्लभः ललिता चन्द्रिका माली माली मालाम्बुजाश्रयः अम्बुजाक्ष महायज्ञदक्ष चिन्तामणिप्रभुः मणिर्दिनमणिश्चैव केदारो बदरीश्रयः बदरीवन सम्प्रीत व्यास सत्यवती सुतः अमरारि निहन्ता च सुधा सिन्धुविधूदयः चन्द्र रविः शिवः शूली चक्री चैव गदाधरः श्रीकर्ता श्रीपतिः श्रीधरः श्रीदेवो देवकीसुतः श्रीपतिः पुण्डरीकाक्ष पद्मनाभो जगत्पतिः वासुदेवो प्रमेयात्मा केशवो गरुडध्वजः नारायण परं धाम देवदेवो महेश्वरः चक्रपाणिकलापूर्णो वेदवेद्यो दयानिधिः भगवान् सर्वभूतेषु गोपाल सर्वपालकः अनन्तो निर्गुणो नित्यो निर्विकल्पो निरञ्जनः निराधारो निराकारः निराभासो निराश्रयः पुरुष प्रणवातीतो मुकुन्द परमेश्वरः क्षणावनिः सार्वभौमो वैकुण्ठो भक्तवत्सलः विष्णुर्दामोदर कृष्णो माधवो मथुरापतिः
देवकी गर्भसम्भूतो यशोधावत्सलो हरिः शिवः सङ्कर्षणः शम्भुर्भूतनाथो दिवस्पतिः अव्ययः सर्वधर्मज्ञः निर्मलो निरुपद्रवः निर्वाणनायको नित्यो नीलजीमूतसन्निभः खलाक्षयश्च सर्वज्ञः कमलारूपतत्परः हृषीकेशपीतवासा वसुदेवप्रियात्मजः नन्दगोपकुमारार्यत्नवनीताशनो विभुः पुराणपुरुषश्रेष्ठः शङ्खपाणिसुविक्रमः अनिरुद्धश्चक्ररथः शार्ङ्गपाणिश्चतुर्भुजः गदाधरसुरार्तिघ्नो गोविन्दो नन्दकायुधः वृन्दावनचरशौरिर्वेणुवाद्यविशारदः तृणावर्तन्तको भीमः साहसी बहुविक्रमः शकटासुरसंहारी बकासुरविनाशनः धेनुकासुरसंहारी पूतनारिर्नृकेसरी पितामहो गुरुः साक्षात् प्रत्यगात्मा सदाशिवः अप्रमेय प्रभुप्राज्ञो प्रतर्क्य स्वप्नवर्धनः धन्यो मान्यो बभो भावो धीरशान्तो जगद्गुरुः अन्तर्यामीश्वरो दिव्यो दैवज्ञो देवसंस्तुतः क्षीराब्धिशयनो दाता लक्ष्मीवाल्लक्ष्मणग्रजः धात्रीपतिरमेयात्मा चन्द्रशेखरपूजितः लोकसाक्षी जगच्चक्षु पुण्यचारित्रकीर्तनः कोटिमन्मथसौन्दर्यजगन्मोहनविग्रहः मन्दस्मिताननो गोपो गोपिका परिवेष्टितः फुल्लारविन्दनयनच्छाणूरान्ध्रनिसूदनः इन्दीवरदलश्यामो बर्हि बर्हावतंसकः मुरलीनिनदाह्लाददिव्यमाल्याम्बरावृतः सुखपोलयुगः शुभ्रो युगलस्तु ललाटकः खम्बुग्रीवो विशालाक्षो लक्ष्मीवाञ्चुबलक्षणः हीनवक्षाश्चतुर्बाहुश्चतुर्मूर्तिस्त्रिविक्रमः कलङ्करहितः शुद्धदुष्टशत्रुनिबर्हणः किरीटकुण्डलधरः खटखान्गदमण्डितः मुद्रिकाभरणोपेतः खटिसूत्रविराजितः मञ्जीररञ्जितपदः सर्वाभरणभूषितः विन्यस्तपादयुगलो दिव्यमङ्गलविग्रहः गोपिकानयनानन्दपूर्णचन्द्रनिभाननः समस्तजगदानन्दसुन्दरो लोकनन्दनः यमुनातीरसञ्चारी राधामन्मथवैभवः गोपनारी प्रियोदन्तो गोपीवस्त्रापहारकः शृङ्गारमूर्तिश्रीदामतारको मूलकारणम् सृष्टिसंरक्षणोपाय क्रूरासुरविभञ्जनः नरकासुरसंहारी मुरारिर्हरिमर्दनः
आदितेयप्रियो दैत्यभीकरो यदुषेकरः जरासन्दकुलध्वंसी कंसारातिसुविक्रमः पुण्यश्लोककीर्तनीय यादवेन्द्रो जगन्नुतः रुक्मिणीरमणः सत्यभामा जाम्बवती प्रियः मित्रविन्दानाग्नजिति लक्ष्मणा समुपासितः सुधाकरकुले जातोऽनन्तप्रबलविक्रमः सर्वसौभाग्यसम्पन्नो द्वारकापट्टने स्थितः भद्रासुर्यसुधानातो लीलामानुषविग्रहः सहस्रषोडशस्त्रीशो भोगमोक्षैकदायकः वेदान्तवेद्यसंवेद्यो वैद्यो ब्रह्माण्डनायकः गोवर्धनधरो नाथः सर्वजीवदयापरः मूर्तिमान् सर्वभूतात्मा आर्तत्राणपरायणः सर्वज्ञः सर्वसुलभः सर्वशास्त्रविशारदः षड्गुणैश्वर्यसम्पन्नः पूर्णकामो दुरन्दरः महानुभावकैवल्यधायको लोकनायकः आदिमध्यान्तरहितः शुद्धसात्विकविग्रहः असमानः समस्तात्मा शरणागतवत्सलः उत्पत्तिस्थितिसंहारः कारणं सर्वकारणम् गम्भीरः सर्वभावज्ञः सच्चिदानन्दविग्रहः विश्वक्सेन सत्यसन्धः सत्यवाक् सत्यविक्रमः सत्यव्रतः सत्यरतः सर्वधर्मपरायणः आपन्नार्तिप्रशमनः द्रौपदीमानरक्षकः कन्दर्पजनकप्राज्ञो जगन्नाटकवैभवः भक्तिवश्यो गुणातीतः सर्वैश्वर्यप्रदायकः दमघोषः सुतद्वेषी बाणबाहुविकण्डनः भीष्मभक्तिप्रदो दिव्यः कौरवान्वयनाशनः कौन्तेयप्रियबन्धुश्च पार्थस्यन्दनसारथिः नारसिंहो महावीरस्तम्भजातो महाबलः प्रह्लादवरदः सत्यो देवपूज्यो भयङ्करः उपेन्द्र इन्द्रावरजो वामनो बलिबन्धनः गजेन्द्रवरदः स्वामी सर्वदेव नमस्कृतः शेषपर्यङ्कशयनः वैनतेयरतो जयी अव्याहतबलैश्वर्यः सम्पन्नपूर्णमानसः योगेश्वरेश्वरः साक्षी क्षेत्रज्ञो ज्ञानदायकः योगी हृत्पङ्कजावासो योगमायासमन्वितः नादबिन्दुकलातीतश्चतुर्वर्गबलप्रदः सुषुम्नामार्गसञ्चारी देहस्यान्तरसंस्थितः देहेन्द्रियमनप्राणः साक्षी चेतप्रसादकः सूक्ष्म सर्वगतो देहि ज्ञानदर्पणगोचरः तत्त्वत्रयात्मको व्यक्तः कुण्डली समुपश्रितः ब्रह्मण्य सर्वधर्मज्ञः शान्तो दान्तो गतक्लमः श्रीनिवासः सदानन्दः विश्वमूर्तिर्महाप्रभुः
सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् समस्तभुवनाधारः समस्तप्राणरक्षकः समस्तः सर्वभावज्ञो गोपिका प्राणवल्लभः नित्योत्सवो नित्यसौख्यो नित्यश्रीर्नित्यमङ्गलः व्यूहार्चितो जगन्नाथ श्रीवैकुण्ठपुराधिपः पूर्णानन्दघनीभूत गोपवेशधरो हरिः कलापकुसुमश्यामकोमलशान्तविग्रहः गोपान् गणावृथोऽनन्तो वृन्दावनसमाश्रयः वेणुवादरतश्रेष्ठो देवानां हितकारकः बालक्रीडासमासक्तो नवनीतस्य तस्करः गोपालकामिनीजारश्चौरझारशिखामणिः परञ्ज्योतिपराकाशपराभासपरिस्फुटः अष्टादशाक्षरो मन्त्रो व्यापको लोकपावनः सप्तकोटिमहामन्त्रशेखरो देवशेखरः विज्ञानज्ञानसन्धानस्थेजो राशिर्जगत्पतिः भक्तलोकप्रसन्नात्मा भक्तिमन्दारविग्रहः भक्तिदारिद्र्यधमनो भक्तानां प्रीतिदायकः भक्तादीनमनापूज्य भक्तलोकशिवङ्करः भक्ताभीष्टप्रदः सर्वभक्ताखौघनिकृन्तनः अपारकरुणा सिन्धुर्भगवान् भक्तितत्परः फलश्रुति श्री गोपाल सहस्रनाम माहात्म्यम् स्मरणात् पापराशीनां खण्डनं मृत्युनाशनम् वैष्णवानां प्रियकरं महारोगनिवारणम् ब्रह्महत्यासुरापानं परस्त्रीगमनं तथा परद्रव्यापहरणं परद्वेषसमन्वितम् मानसं वाचिकं कायं यत्पापं पापसम्भवम् सहस्रनाम पठनात् सर्वं नश्यति तत्क्षणात् महादारिद्र्ययुक्तो यो वैष्णवो विष्णुभक्तिमान् कार्तिक्यां सम्पठेद्रात्रौ शतमष्टोत्तरं क्रमात् पीताम्बरधरो धीमान् सुगन्धैः पुष्पचन्दनैः पुस्तकं पूजयित्वा तु नैवेद्यादिभिरेव च राधाध्यानान्कितो धीरो वनमाला विभूषितः शतमष्टोत्तरं देवी पठेन्नाम सहस्रकम् चैत्रशुक्ले च कृष्णे च कुः संक्रान्तिवासरे पठितव्यं प्रयत्नेन त्रैलोक्यं मोहयेक्षणात् तुलसीमालया युक्तो वैष्णवो भक्तितत्परः रविवारे च शुक्रे च द्वादश्यां श्राद्धवासरे ब्राह्मणं पूजयित्वा च भोजयित्वा विधानतः पठेन्नाम सहस्रं च ततः सिद्धिप्रजायते महानिशायां सततं वैष्णवो यः पठेत् सदा देशान्तरगता लक्ष्मी समायाति न संशयः त्रैलोक्ये च महादेवी सुन्दर्यकाममोहिताः
मुग्धा स्वयं समायान्ति वैष्णवं च भजन्ति ताः रोगी रोगात् प्रमुच्येत भक्तो मुच्येत बन्धनात् भुर्विणी जनयेत् पुत्रं कन्या विन्दति सत्पतिम् राजानो पश्यतां यान्ति किं पुनः क्षुद्रमानवाः सहस्रनाम श्रवणात् पठनात् पूजनात् प्रिये धारणात् सर्वमाप्नोति वैष्णवो नात्र संशयः वंशी बटे चान्यबटे तथा पिप्पलके तव कदम्बपादपतले गोपालमूर्तिसन्निधौ यः पठेद् वैष्णवो नित्यं स याति हरिमन्दिरम् कृष्णेनोक्तं राधिकायै मया प्रोक्तं तथा शिवे नारदाय मया प्रोक्तं नारदेन प्रकाशितम् मया तुभ्यं वरारोहे प्रोक्तं एतत् सुदुर्लभम् गोपनीयं प्रयत्नेन न प्रकाश्यं कथञ्चन शटाय पापिने चैव लम्पटाय विशेषतः न दातव्यं न दातव्यं न दातव्यं कदाचन ध्येयं शिष्याय शान्ताय विष्णुभक्तिरताय च गोदान ब्रह्मयज्ञादिर्वाजपेयशतस्य च अश्वमेधसहस्रस्य फलं पाठे भवेद्ध्रुवम् मोहनं स्तम्भनं चैव मारणोच्चाटनादिकम् यद्यद्वाञ्छति चित्तेन तत्तत् प्राप्नोति वैष्णवः एकादश्यां नरः स्नात्वा सुगन्धिद्रव्यतैलकैः आहारं ब्राह्मणे दत्त्वा दक्षिणां स्वर्णभूषणम् तत आरम्भकर्तास्य सर्वं प्राप्नोति मानवः शतवृतं सहस्रं च यः पठेद् वैष्णवो जनः श्रीवृन्दावनचन्द्रस्य प्रसादात् सर्वमाप्नुयात् यद्गृहे पुस्तकं देवी पूजितं चैव तिष्ठति न मारी न च दुर्भिक्षं नोपसर्गभयं क्वचित् सर्पाद्या भूतयक्षाद्या नश्यन्ते नात्र संशयः श्रीगोपालो महादेवी वसेत् तस्य गृहे सदा गृहे यत्र सहस्रं च नाम्नां तिष्ठति पूजितम् इति श्रीसम्मोहनतन्त्रे पार्वतीश्वरसंवादे श्रीगोपालसहस्रनामस्तोत्रम् सम्पूर्णम्। हरिः ओम् तत्सत्।